सोऽयं हयास्यो भगवान्हृदि मे भातु सर्वदा ॐ भद्रं गर्णभिः देवाः भद्रं वश्ये माक्षभिर्यजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनोभिः व्यशमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 नारदो ब्रह्माणमुपशमेत्योवाच अधीः भगवन्ब्रह्मविद्यां वरिष्ठां यया चिरात् सर्वपापं व्यपोह्य ब्रह्मविद्यां लब्धैश्वर्यवान् भवति ब्रह्मो वाच मन्त्रान् यो वेद सश्रुतिस्मृतितिहासपुराणानि वेदा स सर्वैश्वर्यवान् भवति ते एते मन्त्राः विश्वोत्तीर्णस्वरूपाय चिन्मयानन्दरूपिणे तुभ्यं नमो हयग्रीवविद्याराजाय स्वाहा स्वाहा नमः ऋग्यजुस्सामरूपाय वेदाहरणकर्मणे प्रणवोद्गीठ वपुषे महाश्वशिरसे नमः स्वाहा सर्वा सर्वा बोधया बोधया स्वाहा नमः उद्गीथ प्रणवोद्गीठ सर्ववागीश्वरेश्वर सर्ववेदमया चिन्त्य सर्वं बोधय बोधय स्वाहा स्वाहा नमः ब्रह्मा त्रिरवि सवितृ भार्गव गायत्री त्रिष्टु मनुष्टु छंदाम्सि श्रीमान हयग्रीव परमात्मा देवता इति सोहमिति सौमिति बीजं सोहमिदि शक्तिः सौमिति कीलकम् भोगमोक्षयोर्विनियोगः अकारोकारमकार अकारोकारमकारैरङ्गन्यासः ध्यानम् शङ्खचक्रमहामुद्रापुस्तकाढ्यञ्चतुर्भुजम् सम्पूर्णचन्द्रसङ्काशं हयग्रीवमुपा स्महे श्रीमिति द्वे अक्षरे सौमित्येकाक्षरम् ॐ नमो भगवते इति सप्ताक्षराणि हयग्रीवाय पञ्चाक्षराणि विष्णव इति त्र्यक्षराणि मह्यं मेधां प्रज्ञामिति षडक्षराणि प्रयच्छ स्वाहेति पञ्चाक्षराणि हयग्रीवस्य तुरीयो भवति श्रीमिति द्वे अक्षरे सौमित्येकाक्षरम् आएम ऐ आएम ऐमैमिति त्रीण्यक्षराणि क्लीं क्लीमिति द्वे अक्षरे सौः क्सौरिति द्वे अक्षरे श्रीमित्येकाक्षरम् ॐ नमो भगवत इति सप्ताक्षराणि मह्यं मेधां प्रज्ञामिति षडक्षराणि प्रयच्छ स्वाहेति पञ्चाक्षराणि पञ्चमो मनुर्भवति हयग्रीवैकाक्षरेण ब्रह्मविद्यां प्रवक्ष्यामि ब्रह्मा महेश्वराय महेश्वरः सङ्कर्षणाय सङ्कर्षणो नारदाय नारदो व्यासाय व्यासो लोकेभ्यः प्रायच्छदिति हकारो सकारो मकारो त्रयमेकस्वरूपं भवति सौं बीजाक्षरं भवति बीजाक्षरेण सौम रूपेण दज्जापकानां संपत्सारस्वतो भवतः तत्स्वरूपज्ञानां वैदेही मुक्तिश्च भवति दिक्पालानां राज्ञां नागानां ना किन्नराणां अधिपतिर्भवति हयग्रीवैकाक्षर जपशीलाज्ञया सूर्यादयस्वतः स्वकर्म स्वकर्म हयग्री हयग्रीवैकाक्षरजवशीलाग्नया सूर्यादयस्वतः स्वस्वकर्मणि प्रवर्तन्ते सर्वेषां बीजानां हयग्रीवैकाक्षरबीजमनुत्तमं मन्त्रराजात्मकं भवति सौं हयग्रीवस्वरूपो भवति अमृतं कुरु गुरु स्वाहा तज्जापकानां वाक्सिद्धिः श्रीसिद्धिरष्टाङ्गयोगसिद्धिश्च भवति सौं सकलसाम्राज्येन सिद्धिं गुरुगुरु स्वाहा तानेतान् मन्त्राण्यो वेद अपवित्रः पवित्रो भवति अब्रह्मचारी सुब्रह्मचारी भवति अगम्यगमनात् पूतो भवति पतितसम्भाषणात् पूतो भवति ब्रह्महत्यादिपातकैर्मुक्तो भवति गृहं गृहपतिरिव देही देहान्ते परमात्मानं प्रविशति प्रज्ञानमानन्दं ब्रह्म तत्त्वमसि अयमात्मा ब्रह्म अहं ब्रह्मास्मीति महावाक्यैः प्रतिपादितमर्थं ते एते मन्त्राः प्रतिपादयन्ति स्वरव्यञ्जनभेदेन द्विधा एते अथानुमन्त्रान् जपति यद्वाग्वदन्त्यविचेतनानि राष्ट्रीदेवानान्निषसादमन्त्रा जदस्य ूर्जन्दुदु हेपयागम्सी क्वस्विदस्य परमं जगाम गौरीमिमाय सलिला निदक्खत्य द्विपदी द्विपदि सा चतुष्पदि अष्टापदि नवपदि बभोषी सहस्रा अक्षरा परमेव्योमन् ओष्टाभिधाना नकुली परिवृता पवहि सर्वस्मै वाश ईशानाचारुमामिह वादयेदिति च वाग्रसा स सर्परि बाधामाना बृहन्मिमायजमदग्निदत्ता आसूर्यस्य दुरितादता नः स्वबोधे आसूर्यस्य दुरितादता नः श्वोधेष्वमृतमजुर्यम्

हरि श्री परमात्मने नमः ओ पार्थाय प्रतिबो भगवता नारायणेन स्वयम् व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनी अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणी नमोस्तुते व्यासविशालबुद्धे फुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रदीपः ॐ श्रीपरमात्मने नमः ॐ श्रीपरमात्मने नमः अथ पञ्चमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यच्छ्रेययेतयोरेकं तन्मे ब्रूहि सुनिश्चितम् श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न निर्द्वन्द्वो हि महाबाहो प्रमुच्यते साङ्ख्ययोगो पृथग् बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम् यत्साङ्ख्यैः प्राप्यते स्थानम् तद्योगैरपि गम्यते एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति सन्न्यासस्तु महाबाहो दुःखमाप्तुमयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्ये तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन्श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन्निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशी नवद्वारे पुरे देही नैव न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगम् स्वभावस्तु प्रवर्तते नादत्ते कस्यचित्पापम् न ना चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानम् तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानम् येषान्नाशितमात्मनः तेषामादित्यवज्ञानम् प्रकाशयति तत्परम् तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्य पुनरावृत्तिम् ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनी शुनिचैव स्वपाके च पण्डिताः समदर्शिनः इहैव तैर्जितः येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्मा तस्माद्ब्रह्मणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नो द्विजेत्प्राप्य चा प्रियम् स्थिरबुद्धिरसम्मूढो ब्रह्म विब्रह्मि स्थित स्पर्शेस विंदमसुख्रह्मयुक्ता सुखम क्षयश्ते ये संस्पर्शजा भोग दुखयो नये आद्यन्तवन्तः कौन्तेय न ते शुरमते बुधः शक्नोतीहैव यः सोढुम् का कामक्रोधोद्भवम् वेगम् स युक्तः स सुखी नरः योऽन्तः सुखोऽन्तरारामः तथान्तर्ज्योतिरेवयः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीणकल्मषाः छिन्नद्वैधायथात्मानः सर्वभूतहिते कामक्रोधवियुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शान् कृत्वा बहिर्बाह्यान् चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियमनो बुद्धिः मुनिर्मोक्षपरायणः विगतेच्छाभयक्रोधः यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरम् सुहृदं सर्वभूतानां ज्ञात्वा माम् शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः ॐ श्रीपरमात्मने नमः ॐ श्रीपरमात्मने नमः प्रतिबोधितां भगवता नारायणेन स्वयम् व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीं अष्टादशाध्यायिनी अम्बत्वामनुसन्दधामि भगवद्गीते भवद्वेषिणीं नमोस्तुते व्यासविशालबुद्धे तपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितोज्ञानमयःप्रदीपः ॐ श्रीपरमात्मने नमः ॐ श्रीपरमात्मने नमः अथ षष्ठोऽध्यायः श्रीभगवानुवाच अनाश्रितः कार्यं कर्म करोति यः ससन्न्यासी च योगी च न निरग्निर्न चाक्रियः यं सन्न्यासमिति प्राहुः योगं तं विद्धि पाण्डवा न ह्यसन्न्यस्तसङ्कल्पो योगी भवति कश्चन आरुरुक्षोर्मुनेर्योगम् कर्मकारणमुच्यते योगारूढस्य तस्यैव शमःकारणमुच्यते यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्यते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानम् नात्मानमवसादयेत् आत्मैव यात्मनो बंधुः आत्मैव रिपुरात्मनः बंधुरात्मात्मनस्तस्य येनात्मैव आत्मनाजितः अनात्मनस्तु शत्रुत्वे वर्तेदात्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञानतृप्तात्मा कूटस्थो विजितेन्द्रियः

योगी युञ्जीतसतम् आत्मानं रहसि स्थितः एकाकीयतचित्तात्मा निराशीरपरिग्रहः शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितं नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्यात् योगमात्मविशुद्धये समम् कायशिरोग्रीवम् धारयन्न जलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वम् दिशश्चानवलोकयन् प्रशान्तात्मा विगतभिः ब्रह्मचारिव्रते स्थितः मनः संयम्यमच्चित्तो युक्त आसीद युञ्जन्नेवं सदात्मानम् योगी नियतमानसः शान्तिं शान्तिर्निर्वाणपरमा मत्संस्थामधिगच्छति नात्यश्नतस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथा दीपो निवातस्थो निङ्गते सोपमा स्मृता योगिनो यतचित्तस्य युञ्जतो योगमात्मनः यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानम् पश्यन्नात्मनि तुष्यति सुखमात्यन्तिकं यत्तत् बुद्धिग्राह्यमतीन्द्रियम् वेत्ति यत्र न चैवायम् स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरं लाभम् मन्यतेनाधिकं यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःखसंयोगवियोगं योगसंज्ञ निश्चयेन योक्तव्यो स निश्चयेन योक्तव्यो योगो चेतसा सङ्कल्पप्रभवान् कामान् त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामम् विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरम् ततस्ततो नियम्यैतत् आत्मन्येव वशन्नयेत् शान्तमनसंह्येनम् योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषम् युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्मसंस्पर्शम्

दर्शनः यो मां पश्यति सर्वत्र सर्वञ्चमयि पश्यति तस्याहन्न प्रणश्यामि स च प्रणश्यति सर्वभूतस्थितं व्यो माम् भजत्येकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्म उपम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदना एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलं हि मनः कृष्ण प्रमाधिबलवद्दृढम् तस्या हम निग्रहम अन्ये वायोरिवसु श्री भगवानुवाचम असमशयम् महाबाहो मनोदर निग्रहम् जलम् अभ्यासे न तु काउंतेया वैराग्ये न जग्रहियते असंयतात्मना योगो दुष्प्राप इति मे मतिः पश्यात्मना तु यतता शक्योवाप्तुमुपायतः अर्जुन उवाच अयतिश्रद्धयोपेतो योगाच्चलितमानसः अप्राप्य योगसंसिद्धिम् आ गतिं कृष्ण गच्छति त्वच्छिन्नो भयविभ्रष्टः छिन्नाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयङ्कृष्ण छेत्तुमर्हस्य शेषतः त्वदन्यः संशयस्यास्य छेत्ता नह्युपपद्यते श्रीभगवानुवाच पार्थनैवेहनामुत्र विनाशस्तस्य विद्यते नहि कल्याणकृतकश्चित दुर्गतिं तात गच्छति प्राप्य पुण्यकृतां लोकान् उषित्वा शाश्वती समाः शुचिनां श्रीमतां योगभ्रष्टोऽभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरम् लोके जन्म यदीदृशमम् तत्र तम् बुद्धिसंयोगम् लभते पौर्वदेहिकम् यते जतो भूय संसि गुर नंदना पूर्वाभ्यास तेन ह्रियते ह्यवशि सह पूर्वाभ्यास तेन ह्रीयते ह्यवशि सह जिज्ञासुरपि योगस्य शब्दब्रह्मातिवर्तते प्रयत्नाद्यतमानस्तु योगी संशुद्ध अनेकजन्मसंसिद्धः ततो याति पराङ्गतिम् तपस्विभ्योऽधिको योगी

समेयुक्ततमो मतः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः ॐ श्रीपरमात्मने नमः ॐ धर्ममधर्ममुत्खनयितुम् श्रीभक्तिधर्मांगतो जातायोत्तरकोसलेषु दयया सर्वेश्वरे शाय च तृप्तिं वाक्यसुधारसैर्विदधते नैजैर्निजानां मुहुः तस्मै श्रीहरये नमोऽस्तु सहजानन्दाय सद्वर्णिने ॐ अवतारिणे श्रीस्वामिनारायणाय नमो नमः ॐ श्रीहरिकृष्णाय नमो नमः ॐ श्रीपूर्णपुरुषोत्तमाय नमो नमः ॐ अवतारिणे श्रीस्वामिनारायणाय नमो नमः ॐ श्रीहरिकृष्णाय नमो नमः ॐ શ્રી પૂર્ણપુરુષોત્તમાય નમો નમ સ્વામિનારાયણ હરે સ્વામિનારાયણ હરે સંવત અઢારસો સત્યોતેરના શ્રાવણવદી અમાસને દિવસે સ્વામીશ્રી સહજાનંદજી મહારાજ ગામશ્રી સારંગપુર મધ્યે ખાચરના દરબારમાં ઉત્તરાદે દ્વાર ઓરડાની ઓસરીએ ઢોલિયા ઉપર વિરાજમાન હતા અને સર્વ શ્વેતવસ્ત્ર ધારણ કર્યા હતા અને પોતાના મુખારવિંદની આગળ મુનિ તથા દેશદેશના હરિભક્તની સભા ભરાઈને બેઠી હતી પછી મુક્તાનંદ સ્વામીએ પ્રશ્ન પૂછ્યો જે પુરુષ પ્રયત્નશાસ્ત્રમાં કહ્યું છે તે પુરુષ પ્રયત્ને કરીને કેટલું કામ થાય છે અને પરમેશ્વરની કૃપાએ કરીને કેટલું કામ થાય છે પછી શ્રીજી મહારાજ બોલ્યા છે સદ્ગુરુને સત્શાસ્ત્રને વચને કરીને દ્રઢ વૈરાગ્યને પામ્યો હોય અને દ્રઢ શ્રદ્ધાવાન હોય અને અષ્ટ પ્રકારનું જે બ્રહ્મચર્ય તેને અતિ દ્રઢ પાળતો હોય અને અહિંસા ધર્મને વિશે દ્રઢ પ્રીતિવાન હોય અને આત્મનિષ્ઠા પણ અતિ પરિપક્વ હોય તો તેને માથેથી જન્મ મરણની નિવૃત્તિ થઈ જાય છે જેમ શાળને માથેથી ફોતરું ઉતર્યું તે શાળ પછી ઊગે નહીં જેમ શાળને માથેથી ફોતરું ઉતર્યું તે શાળ પાછી ઊગે નહીં તેમ કહ્યા એવે ગુણે કરીને જે યુક્ત હોય તે અનાદિ અજ્ઞાનરૂપ જે માયા તેથી છૂટે છે ને જન્મ મરણ થકી રહિત થાય છે ને આત્મસત્તાને પામે છે આટલું તો પુરુષ પ્રયત્ને કરીને થાય છે અને પરમેશ્વરની કૃપા પણ જે એવે લક્ષણ યુક્ત હોય તે ઉપર જ થાય છે અને જ્યારે પરમેશ્વરની કૃપા થાય ત્યારે એ ભગવાનનો એકાંતિક ભક્ત થાય છે અને શ્રુતિએ કહ્યું છે જે નિરંજનઃ પરમંમ સામ્ય મુપેતી એ શ્રુતિનો એ અર્થ છે જે અંજન જે માયા તે થકી જે રહિત થયો તે ભગવાનના તુલ્યપણાને પામે છે કહેતા જેમ ભગવાન શુભ અશુભ કર્મે કરીને બંધાતા નથી તેમ તે મુક્ત પણ શુભ અશુભ કર્મે કરીને બંધાય નહીં અને જેમ લક્ષ્મીજી છે તે હેતે કરીને ક્યારેક તો ભગવાનના સ્વરૂપમાં લીન થઈ જાય છે ને ક્યારેક તો નોખા રહ્યા થકા ભગવાનની સેવામાં રહે છે તેમ તે ભક્ત પણ અતિશય હેતે કરીને ભગવાનને વિશે ક્યારેક તો લીન થઈ જાય છે અને ક્યારેક તો મૂર્તિમાન થકો ભગવાનની સેવામાં રહે છે અને જેમ ભગવાન સ્વતંત્ર છે તેમ એ ભગવાનનો ભક્ત પણ સ્વતંત્ર થાય છે આવી રીતની જે સામર્થ્ય તે તો ભગવાનની કૃપા થકી આવે છે પછી નિત્યાનંદ સ્વામીએ પૂછ્યું છે જેમાં એ સર્વે અંગ સંપૂર્ણ હોય તેની ઉપર તો ભગવાનની કૃપા થાય છે અને જો એ અંગમાંથી કાંઈક ન્યૂનતા હોય તો તેની શી ગતિ થાય છે પછી શ્રીજી મહારાજ બોલ્યા છે વૈરાગ્ય બ્રહ્મચર્ય શ્રદ્ધા અહિંસા ધર્મ અને આત્મનિષ્ઠા એમાંથી કોઈ અંગમાં ન્યૂનતા હોય તો આત્યંતિક મોક્ષ જે ભગવાનનું અક્ષરધામ તેને તો ન પામે અને એ વિના બીજા જે ભગવાનના ધામ છે તેને પામે અથવા વધુ સવાસનિક હોય તો દેવલોકને પામે જે દેવલોકને ભગવાનના ધામ આગળ મોક્ષ ધર્મને વિશે નરક તુલ્ય કહ્યા છે અને દેવતામાંથી મનુષ્ય થાય ને મનુષ્યમાંથી વળી દેવતા થાય અને અનેક જન્મ સંસિદ્ધ પરામ પરામગતિ એ શ્લોકનો પણ એ જ અર્થ છે જે ભગવાનનો ભક્ત સવાસનિક હોય તે નરક ચોરાશીમાં તો ન જાય અને દેવતામાં અને મનુષ્યમાં તો અનંત જન્મ ધરે પછી જ્યારે પૂર્વે કહ્યા એવા વૈરાગ્યાદિક લક્ષણે યુક્ત થાય ત્યારે જ ભગવાનની કૃપાનું પાત્ર થાય અને પછી ભગવાનનો એકાંતિક ભક્ત થઈને ગુણાતીત એવું જે ભગવાનનું અક્ષરધામ તેને પામે છે માટે એક જન્મે અથવા અનંત જન્મે પણ જે દિવસ પ્રથમ કહ્યા એવે લક્ષણ યુક્ત થઈને અતિશય નિર્વાસનિક થશે ત્યારે જ ભગવાનની કૃપાનું પાત્ર થશે અને આત્યંતિક મોક્ષને પામશે પણ તે વિના તો નહીં જ પામે પછી નૃસિંહાનંદ સ્વામીએ પૂછ્યું છે આ દેહ કરીને જ સર્વે કસર માત્ર મટી જાય એવો કોઈ ઉપાય છે પછી શ્રીજી મહારાજ બોલાજે જો ખબરદાર થઈને મંડે તો આને આ દેહે જ સર્વે કસર મટી જાય અથવા દેહ દેહપર્યંત કસર ન મટી હોય અને અંત અંતસમે જ નિર્વાસનિક થાય અથવા દેહ દેહપર્યંત કસર ન મટી હોય અને અંત અંતસમે જ નિર્વાસનિક થાય ને ભગવાનને વિશે અતિશય પ્રીતિ થાય તો અંતકાળે પણ ભગવાનની કૃપા થાય ને ભગવાનના ધામને પામે માટે એક દેહે અથવા અનંત દેહે અથવા અંત સમય એક ઘડી મૃત્યુવાળી રહી હોય ત્યારે પણ જો અતિશય ભગવાનને વિશે વૃત્તિ જોડાઈ જાય તો તે ભક્તને કોઈ જાતની કસર રહેતી નથી ઇતિવચનામૃતમ એવી રીતે સારંગપુરનું અગિયારમું જે તે થયું Wow.